शुभैव राजुर्भवाम् आयुराजुर्भवाम् धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः चिरञ्जीव चिरञ्जीव सुखी भव शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति समस्तदेवता संपूर्ण अनुग्रह प्रसादेन शीघ्रमेव आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु अखंडलक्ष्मी दिनदिनाभिवृद्धिरस्तु समस्त शुभकार्येषु सर्वदा दिग्विजयिता सिद्धिरस्तु वृत्तिरीत्या व्यापाररीत्या उद्योगरीत्या अखंडलक्ष्मी दिनदिनाभिवृद्धिरस्तु। नाभ्या आसीदन्तरिक्षं शीर्ष्णोजौ संवर्तदा पद्यामोऽब्धिः सहस्रातदा लोकागमः कल्पयन् वेदाहमेदं पुरुषं महान्तम्। మన విజయవాడ బోధానంద ఆశ్రమంలో చాలా అంగరంగ వైభవంగా అభిషేకము పూజ జరిగిందండి. సర్వే జన సుఖినో భవంతు. నమస్తే.